ओम गुरुकालेन शिवाय भवन्तु शिवं भवन्तु शिवं भवन्तु शिवाय शान्तिनः भवन्तु। ॐ श्री वैष्णवे नमः, श्री वैष्णवे नमः, श्री वैष्णवे नमः। अपवित्रं पवित्रं प्रस्याः पापं पाप्माः पापात्मा पापसम्भवः त्राहिनं पुनर्गाभ्य रक्ष्यमां शरणं गतेः सर्वपापो हरारे सर्वक्लेशो हरारे सर्वदुःख महादेवी गायत्री छन्दावद्रभ्यो नमः। सर्वेभ्यः श्री ह्रीं क्लीं कृष्णाय बटुकाय नमः। बटुग्रहणे कालेन वेदे नमः। ॐ ह्रीं क्लीं कृष्णाय बटुकाय नमः। बटुग्रहणे कालेन। नमस्कार। त्वं श्यामाहं पद्माख्यं विधवासनः कदम्बमालिन कृष्णः ध्यायति आशीर्वदि। ॐ चन्दनस्य महापुण्या भविता पापनाशनः आपतरसनित्याः एषु नमः। चन्दनस्य समर्पयामि। भूर्भुवः गणपत्यादि पञ्चदेवताभ्यो नमः। श्रीमान् गणाधिपतये नमः। वाणीर्भ्यो नमः। सचिवभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वाधिपतिभ्यो नमः। घटगणपत्यादि पञ्चदेवताभ्यो नमो नमः। भूर्वशः भूरसि विमरसि दितिरसि स्वधायं विश्वस्य भूमिषं धरित्री पृथिवीं यथाः पृथिवीं। भूर्वशः घटगणपत्यादि पञ्चदेवताभ्यो नमः। भूमिस्नानं समर्पयामि। ॐ ध्यानगणपतिः गणपत्यादि पञ्चदेवताभ्यो नमः। गणपत्यादि पञ्चदेवताभ्यो समर्पयामि। ॐ गन्धपरन्दराध्याने वृक्षं करिष्मिणि ईश्वरं देवानां त्वमेवं प्रवेश्यं किन्नरीव प्रधनसमनाथो वासो प्रमेयं प्रजैदिवः भूतसिंहायनार्चनवादिग्राचावृन्ननामहे। ॐ गणपत्यादि पञ्चदेवताभ्यो नमः। मन्दमुखः किन्नरीवं समर्पयामि। पर्णाय चं चं नमः। पर्णं सादय च नमः। कौतुकनमानाय चं च विघ्नदे चं नमः। गणपत्यादि पञ्चदेवताभ्यो पञ्चवल्लवायं समर्पयामि। यासोति प्रवजातं ईश्वरं शब्दं नमामि, शब्दं नमामि, शब्द च। गणपत्यादि पञ्चदेवताभ्यं शब्दं त्रिकलं सार्वभौम समर्पयामि। प्रातं रवेनं अविता रवेनं अवे अवेशो अवेशो प्रातर्विधानवग्रभ्यो नमः। नवग्रभ्यो नमः। वायामि नवग्रभ्यः समर्पयामि। जाफलानि जाफला पुष्पाणि पुष्पाणि पुष्पाय मञ्चतङ्गनितमरुवस्याः घटगणपत्यादि पञ्चदेवताभिन्नादिकृशः उदं समर्पयामि। पञ्चाभ्यं भद्रं त्रिशाकोशवृषेः छन्दाः यज्ञं भद्रग्रहणकालेन गणितः गणपत्यादि पञ्चदेवताभ्यः नारदेशं समर्पयामि। जग्ञमुद्रकालेन समर्पयामि। काण्डकन्दं प्राहसं पुरुषं पुरुषं प्रेदानं देवानं सचेतनं समर्पयामि। गणपत्यादि पञ्चदेवताभ्यः एषं द्रव्यं समर्पयामि। नमस्ते वरूपाणि विष्णवे परमात्मने वयं नमः। बलपुरुषः वृन्दानाय कालेन तुर्यं मनसं ब्रह्माहं नारायणमनाहरम् आनन्दं सर्वपुष्पागुरेणं परमेश्वरी श्रीलक्ष्मीनमः। रत्नपादानि रूपमैशानं सर्वं लोकगणपत्यादि पञ्चदेवताभ्यः नमः। दुर्गापुरकरणं पुष्पं समर्पयामि। गणपत्यादि पञ्चदेवताभ्यः नमः। आत्मे नमः। गणपत्यादि पञ्चदेवताभ्यः नमः। पादात्मे नमः। गणपत्यादि पञ्चदेवताभ्यः नमः। पादमध्यन्तः गणपत्यादि पञ्चदेवताभ्यः धूपं स्वाहा धूपाग्निपत्यादि। नमः। ॐ विष्णु पुण्याहं पुण्याहं वदमस्तु गोब्राह्मणं सन्तिन हर भवन्तु राजन्दिन हर भवन्तु। गङ्गादिं समर्पयामि। प्रियापैरम्भकालनर्वे घटगणपत्यादि पञ्चदेवताभ्यः पूजा एष नमः। दिवासाय पूजाकर्मणकालेन संकल्पक्रमेण